इदम् आकाशवाण्याः दिल्ली केन्द्रम् आगच्छतः शृणुयाम वार्ताम्। वार्तायाः विषयः अस्ति संस्कृते सनातनधर्मस्य महत्त्वम्। वार्ताकर्त्र्यः सन्ति आचार्या मीरा द्विवेदिनः। किं नाम सनातनं? कश्च धर्मः? कोऽस्य प्रतिष्ठाता? कः मूलाधारः? काश्च मान्यताः? इति जिज्ञासाः भवन्ति प्रायशः। अत उच्यते सनातनं नाम यत् नित्यम् अनादि अनन्तं शाश्वतम् अनवच्छिन्नं तत् सनातनम्। अस्य न आदि न च अन्तः। धर्मो नाम आजीवनं किं कर्तव्यं किम् अकर्तव्यम् इति रूपेण अङ्गीकरणीया जीवनपद्धतिः। शतपथब्राह्मणः वदति धर्मो य एषः तपत्येषः हीदं सर्वं धारयत्येनेदं सर्वं धृतम्। अतः दानादिनियमैः सर्वान् संशोध्य सर्वान् व्यवस्थाप्य दानशीलत्यागौदार्यैः सर्वं धारयति इति स धर्मः। अतः विश्वस्य व्यवस्थाया आधारः धर्मः। पन्थः सम्प्रदाय स्थानीयः रिलिजन् शब्दः न धर्मस्य शब्दस्य पर्यायः। पन्थानः सम्प्रदायाश्च अनेके सन्ति, किन्तु धर्मः एक एव, स तु सनातन एव। न जानाति कोऽपि यत् कोऽस्य प्रतिष्ठाताः अपौरुषेयाः वेदाः अस्याः अनाद्यनवच्छिन्न सनातन धर्मस्य परम्परायाः मूलाधाराः सन्ति। अतः वेद प्रमाणेन बोध्याः वेदसम्मताः कर्तव्या कर्तव्यनिर्धारकाः विधेयनियमाः आचाराश्च सनातन धर्मत्वेन ज्ञेया। संस्कृते निबद्धा श्रुति स्मृतयः सनातन धर्मस्य दृढाधाराः। मनु वदति वेदोऽखिलो धर्ममूलम्। अपौरुषेयाः वेदाः सनातन धर्मस्य दिग्दर्शकाः मूलग्रन्थाः। चत्वारो वेदाः ऋग्वेदः यजुर्वेदः सामवेदः अथर्ववेदश्च श्रुतिरूपा तदनुसारिण्यः धर्मावबोधिकाः मनु याज्ञवल्क्य शङ्कः हरितपराशरादिभिः आचार्यैः विरचिताः अनेकाः स्मृतयः सनातन धर्मे विशिष्टं महत्त्वं धारयन्ति। वेदस्य विचाराणां विस्तारः एव ब्राह्मण आरण्यकोपनिषद वेदाङ्गादिषु वैदिक साहित्यस्य ग्रन्थेषु वर्तते। एतेषां सारं गृहीत्वा कर्तव्या कर्तव्यबोधका पुराणेतिहासग्रन्थाः अपि सन्ति। रामायण महाभारत ग्रन्थौ इतिहासत्वेन स्वीक्रियेते। पुराणेषु सर्ग प्रतिसर्ग वंशादिचरितैः सह धर्माधर्मनिर्धारकतत्त्वानां समावेशः अपि अस्ति। एतेषां व्याख्यान टीका विवृतादयः सांख्यादिषड्दर्शनग्रन्थाः अपि श्रुति निर्दिष्ट सनातन धर्मस्य विस्तारकाः सन्ति। सनातन धर्मस्य चत्वारो मूल सिद्धान्ताः सन्ति, ये विश्वबन्धुत्वस्य विश्वशान्तैश्च मार्गम् उद्भासयन्ति। प्रथमः सिद्धान्तः एकं सद्विप्रा बहुधा वदन्ति, अर्थात् परं तत्त्वं सत्यम् एकमेव। विद्वांसः तं विविधैः नामभिः स्मर्यते। सनातन धर्मः अध्यात्मप्रधानः, अतः आत्मनः यथार्थस्वरूपस्य परिज्ञानं जीवनस्य लक्ष्यं वर्तते। एतदर्थं मन्यते यत् सर्वस्मिन् एक एव परमात्मनः निवासत्वात् आत्मवत् सर्वभूतानि द्रष्टव्यानि सन्ति। आत्मवत् सर्वभूतेषु स पश्यति। सनातन धर्मस्य द्वितीयः सिद्धान्तः अस्ति वसुधैव कुटुम्बकम्, अर्थात् निखिलं विश्वम् एकं कुटुम्बं परिवारो वास्ति। इयं भावना विश्वमैत्रीं पारस्परिकीम् एकतां सामञ्जस्यं च प्रवर्धयति। विश्वस्य सर्वेषां मानवानां परस्परसम्बद्धतां निर्भरतां प्रवर्धयति। सनातन धर्मस्य तृतीयः महत्त्वपूर्णः सिद्धान्तः अस्ति सर्वे भवन्तु सुखिनः। सनातन धर्मस्य इयं भावना संसारस्य समेषां चराचर प्राणिनां कल्याणाय प्रेरयति। इयं भावना लोककल्याणाय दान दया क्षमा करुणा मुदिता मैत्री करुणा सहिष्णुतादीनां विकासाय प्रेरयति। यज्ञदानादि परम्पराणां मूले सर्वहितकारिणी सर्वसुखकारिणी इयमेव भावना वर्तते। सनातन धर्मस्य चतुर्थः सिद्धान्तः अस्ति यत् पिण्डे तत् ब्रह्माण्डे। यत्किञ्चित् देहे अस्ति तत् ब्रह्माण्डेऽपि वर्तते। जीवात्मनः शरीरस्य ब्रह्माण्डस्य अनन्तशक्तिभिः सह सामञ्जस्यम् आवश्यकम्। इयं भावना सहास्तित्वस्य समन्वयवादस्य उपरि प्रतिष्ठिता। यत् व्यष्टये हितकारी तत् समष्टयेऽपि हितकारी। अतः सनातन धर्मे सर्वेषां प्रति समानभावः विद्यते। ऋग्वेदेऽपि कथितं समानीवः आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वः सुसहासति।
एते सिद्धान्ताः सनातनधर्मे साध्यभूताः। एतेषां साधनत्वेन अनेके साधनभूताः उपायाः प्रचलिताः सन्ति। यथा धर्म अर्थ काम मोक्षात्मकं पुरुषार्थचतुष्टयं मानवजीवनस्य समग्रविकासाय नैतिकस्तरम् उन्नेतुं साधनत्वेन कल्पितम्। धर्मानुसारिणौ अर्थकामौ लौकिकजीवनस्य मोक्षश्च चरं प्राप्तव्येन पारलौकिकाभ्युत्थानस्य आधाराः सन्ति। धर्मः इतोऽभ्युदय निःश्रेयससिद्धिः। अभ्युदयसिद्धिः जनकल्याणार्थं विधीयमानेन इष्टापूर्थ तीर्थाटन यज्ञ यागोपासनादि माध्यमेन सम्पाद्यते। प्राचीनकाले यदा यज्ञाः भवन्ति स्म तदा तेषु दानादीनां कार्यमपि भवति स्म। यथा रघु सर्वजित यज्ञे निज समग्रां सम्पत् याचकेभ्यः अदात्। ऋग्वेदः कथयति केवलाघी भवति केवलादि। यः उदरं भरि भवति स केवलं पापान् भुनक्ति। भुञ्जन्ते ते त्वघं पापाः ये पचन्त्यात्मकारणात् गीतापि निर्दिशति। सर्वजनहिताय इत्यस्य भावना सनातनधर्मस्य मूलसिद्धान्तेषु स्वीक्रियते। अर्थोपार्जनं कृत्वा कामानां सम्पूर्तिश्च मानवजीवनस्य स्वाभाविकी प्रवृत्तिः अस्ति। वेदः कथयति वयं स्याम पतयो रयीणां। रयिः अर्थात् सम्पत्तिः शतहस्तेन समाहराय सहस्रहस्तेन संकिराय भवितव्या। संग्रहणापेक्षया लोककल्याणाय तस्या वितरणं भवेत्। एतैः स्वोपार्जितवित्तस्य जनकल्याणाय वितरणं धार्मिकं कृत्यं मन्यते। धर्मविहीनः कामः अपि न कदापि श्रेयसे भवति। अतः अयं धर्मसम्मतः स्यात्। यथा उच्यते धर्माविरुद्धः कामोऽस्मि भूतेषु भरतर्षभ। धर्मार्थ काम मोक्षाणाम् आरोग्यं मूलमुत्तमम् इति चरकस्य कथनम्। शरीरस्य स्वास्थ्यस्य मनसापि नैकटिकः सम्बन्धः। शरीरस्य मनसः आरोग्याय यम नियम आसन प्राणायाम प्रत्याहार धारणा ध्यान समाधयः योगाङ्गाः सनातन धर्मे साधनत्वेन अङ्गीकृताः। एतैः शरीरस्य मनसः उभयोः शुद्धिः भवति। अहिंसा सत्य अस्तेय ब्रह्मचर्या परिग्रहाः यमाः सन्ति। शौच संतोष तपस्वाध्याय ईश्वर प्रणिधानानि चेति नियमाः सन्ति। अनेन चित्तेन सह शरीरस्यापि आरोग्यं वर्धते। समाधेः पराकाष्ठा मोक्षे प्रतिफलति। ईश्वरस्य वाचकत्वेन ओंकारः प्रतीकचिह्नत्वेन मन्यते। यथा उच्यते प्रणवस्तस्य वाचकः। धारणा ध्यानाभ्यां सगुणप्रतीकस्य परिकल्पना सनातन धर्मे अङ्गीकृता। चित्तशोधनाय प्रकृतिः कणे कणे ईश्वरस्य निवासः मन्यते। ईशावास्यमिदं सर्वम् इति सर्वत्र प्रथितम्। अतः शनैः शनैः प्रकृतेः सर्वेषु आकाश वायु जलाग्नि पृथिवी सूर्य चन्द्रादि तत्त्वेषु देवत्वभावनायाः विकासः सञ्जातः। अनेन बहुदेववादस्य प्रतिष्ठा अभवत्। सर्वेषु चराचरेषु एक एव आत्मा अस्ति। अनया भावनया अहिंसा करुणा मैत्री सहिष्णुतादि नैतिकगुणानां विकासः अभूत्। तदेकं तत्त्वं विहाय अनेकत्वम् आधारीकृत्य ये नियमाः या पूजा उपासना पद्धतयः तीर्थसेवनं कर्मकाण्ड प्रविधयः निर्मिताः सन्ति तत् सनातन धर्मस्य अन्तिमं सत्यं नास्ति। प्रत्युत परम सत्तायाः अनुसन्धानाय एते मार्गभूतानि तदधिगन्तुं साधकाः विविधान् मार्गान् अनुसरन्ति। केचन शैवाः वैष्णवाः केचन शाक्ताः केचन बौद्धाः केचन अर्हन्ताः इति। यथा विविधा नद्यः विविधेषु मार्गेषु शरन्त्यः एकं सागरं प्रति यान्ति सागरे एकाकाराः भवन्ति तथैव सर्वे पन्थाः एकस्य परम तत्त्वस्य साक्षात्कारं कारयन्ति। यथा शिव महिम्न स्तोत्रे कथितं रुचीनां वैचित्र्यात् ऋजकुटिल नाना पथजुषां नृणामेको गम्य त्वमसि पयसामर्णव। यद्यपि वर्तमान समये सनातन पदं हिंदू धर्मस्य पर्यायत्वेन मन्यते परं सत्यमिदमस्ति यत् भारतभूमौ जायमानाः बौद्ध जैन सिक्खादि धर्माः एकस्य सनातनस्य एव धारायाः प्रवाहाः सन्ति। अतः एतेषु धर्मेषु अपि आध्यात्मिकतायाः प्राधान्यम् अस्ति।
एवं वयं पश्यामः यत् सनातनधर्मः समाजस्य व्यक्तेश्च उभयोः लौकिक-पारलौकिक उभयकल्याणाय सततं चिन्तयति, सामाजिकसौहार्दं वर्धयति। संस्कृतभाषा च अस्याः समृद्धसनातनपरम्परायाः संवाहिका इति निश्चप्रसम्। सम्प्रति वयं शृण्वन्तः आसन् वार्तां, यस्याः विषयः आसीत् संस्कृते सनातनधर्मस्य महत्त्वम्। वार्ताकर्त्र्यः आसन् आचार्या मीराद्विवेदिनः। अनेनैव सार्धं कार्यक्रमोऽयं सम्पन्नतां याति। धन्यवादाः।